ಭಕ್ತಜನಾನಾಂ ಕ್ಷೇಮಸ್ಥೈರ್ಯ ವಿಜಯವೀರ್ಯ ಅಭಯ ಆಯುರಾರೋಗ್ಯ ಐಶ್ವರ್ಯ ಅಭಿವೃದ್ಧ್ಯರ್ಥಂ ಧರ್ಮಾರ್ಥ ಕಾಮ್ಯಮೋಕ್ಷ ಚತುರ್ವಿಧ ಫಲಪುರುಷಾರ್ಥ ಸಿದ್ಧ್ಯರ್ಥಂ ಮನೋವಾಂಚತ ಫಲಪೂರ್ಣ ಸಿದ್ಧ್ಯರ್ಥಂ ಆರೋಗ್ಯ ದೃಢಗಾತ್ರ ವಜ್ರಶರೀರಾಭಿವೃದ್ಧ್ಯರ್ಥಂ ಲೋಕಕ್ಷೇಮಾಭಿವೃದ್ಧ್ಯರ್ಥಂ ಶ್ರೀ ಪದ್ಮಾವತಿ ಶ್ರೀನಿವಾಸ ಕೃಪಾಕಟಾಕ್ಷ ಸಿದ್ಧ್ಯರ್ಥಂ ಕಲ್ಯಾಣ ಮಹೋತ್ಸವಂ ಆಚಾರ್ಯ ಮುಖೇನ ಅಧ್ಯಕರಿಷ್ಯೆ ಸರ್ವಂ ಶ್ರೀ ವೆಂಕಟೇಶಾರ್ಪಣಮಸ್ತು. ಗೋವಿಂದ. विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः
धावित्रमष्टाकपालं प्रातर्निर्वपति अष्टाक्षरा गायत्री गायत्रं प्रातः सवना देवैनं गायत्र्याश्छन्दसोऽधिनिर्मिमीते अथो प्रातः सवनमेव तेनाप्नोति गायत्रीं छन्दः सवित्रे प्रसवित्र एकादशकपालं मध्यन्दिने एकादशाक्षरा त्रिष्टुप् त्रैष्टुभं माध्यन्दिनगं सवनं माध्यन्दिना देवैनगं सवनात् त्रिष्टुभश्छन्दसोऽधिनिर्मिमीते अथो माध्यन्दिनमेव सवनन्तेनाप्नोति त्रिष्टुभं छन्दः सवित्र सवित्रे द्वादशकपालमपराह्णे द्वादशाक्षरा जगति जागतं तृतीयसवना देवैनं जगत्याश्छन्दसोऽधिनिर्मिमीते अथो तृतीयसवनमेव तेनाप्नोति जगतीं छन्दः ईश्वरो वा अश्वः प्रमुक्तः परावतङ्गन्तोः इह धृतिस्वाहेह विधृतिस्वाहेहरन्ति स्वाहेहरमति स्वाहेति चतस्र आहुतिर्जुहोति चतस्रो दिशः दिग्भिरेवैनं परिगृह्णाति आश्वत्थो व्रजो भवति प्रजापतिर्देवेभ्यो निलायत अश्वो रूपं कृत्वा सोऽश्वत्थे संवत्सरमतिष्ठत् तदश्वत्थस्याश्वत्थत्वं यदाश्वत्थो व्रजो भवति स एवैनं योनौ प्रतिष्ठापयति ब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामित्याह ब्राह्मण एव ब्रह्मवर्चसं दधाति तस्मात् पुरा ब्राह्मणो ब्रह्मवर्चस्य जायत अस्मिन् राष्ट्रे राजन्य इषव्यः शूरो महारथो जायतामित्याह राजन्य एव शौर्यं महिमानं दधाति तस्मात् पुरा राजन्य इषव्यः शूरो महारथो जायत दोग्ध्रीधेनुरित्याह धेन्वामेव पयो दधाति तस्मात् पुरा दोग्ध्रीधेनुरजायत वोढा नड्वानित्याह अनदुष्येव वीर्यं दधाति तस्मात् पुरा वोढा नड्वा न जायत आशुः सप्तिरित्याह अश्व एव जवं दधाति तस्मात् पुराशुरश्वो जायत पुरन्धिर्योषेत्याह योषित्येव रूपं दधाति तस्मात् स्त्रीयुवतिः प्रिया भावुका जिष्णुरथेष्ठा इत्याह आह वै तत्र जिष्णुरथेष्ठा जायते यत्रैतेन यज्ञेन यजन्ते सभेयो युवेत्याह यो वै पूर्ववयसि स सभेयो युवा तस्माद्युवा पुमान् प्रियो भावुकः आस्य यजमानस्य वीरो जायतामित्याह आह वै तत्र यजमानस्य वीरो जायते यत्रैतेन यज्ञेन यजन्ते निकामे निकामे नः पर्जन्यो वर्षत्वित्याह निकामे निकामे ह वै तत्र पर्जन्यो वर्षति यत्रैतेन यज्ञेन यजन्ते फलिन्यो न ओषधयः पच्यन्तामित्याह फलिन्यो ह वै तत्र औषधयः पच्यन्ते यत्रैतेन यज्ञेन यजन्ते योगक्षेमो नः कल्पतामित्याह कल्पते ह वै तत्र प्रजाभ्यो योगक्षेमः यत्रैतेन यज्ञेन यजन्ते प्रजापतिर्देवेभ्यो यज्ञान् व्यादिशत् स आत्मन्नश्वमेधमधत्त तन्देवा अब्रुवन् एष वाव यज्ञः यदश्वमेधः अप्येव नोत्रास्त्विति तेभ्य एतानन्न होमान् प्रायच्छत् तान् जुहोत् तैर्वै स देवान् प्रीणात् यदन्न होमान् जुहोति देवानेव तैर्यजमानः प्रीणाति आज्येन जुहोति अग्नेर्वा एतद्रूपं यदाज्येन जुहोति अग्निमेव तत्प्रीणाति मधुना जुहोति महत्यैव एतद्देवतायै रूपं यन्मधुना जुहोति महतीमेव तद्देवतां प्रीणाति तण्डुलैर्जुहोति वसूनां वा एतद्रूपं यत्तण्डुलाः
यत्तण्डुलैर्जुहोति तत्प्रीणाति पृथुकैर्जुहोति रुद्राणां वा एतद्रूपम् यत्पृथुकैर्जुहोति रुद्रानेव तत्प्रीणाति लाजैर्जुहोति आदित्यानां वा एतद्रूपम् यल्लाजैर्जुहोति आदित्यानेव तत्प्रीणाति करम्बैर्जुहोति विश्वेषां वा एतद्देवानागं रूपम् यत्करम्बैर्जुहोति विश्वानेव तद्देवान् प्रीणाति धानाभिर्जुहोति नक्षत्राणां वा एतद्रूपम् यद्धानाभिर्जुहोति नक्षत्राण्येव तत्प्रीणाति सक्तुभिर्जुहोति प्रजापतेर्वा एतद्रूपम् यत्सक्तुभिर्जुहोति प्रजापतिमेव तत्प्रीणाति वसूस्यैर्जुहोति सर्वासां वा एतद्देवतानागं रूपम् यन्वसूस्यैर्जुहोति सर्वा एव तद्देवताः प्रीणाति प्रियङ्गुतण्डुलैर्जुहोति प्रियाङ्गाः वै नामैते एतैर्वै देवा अश्वस्याङ्गानि समदधुः यत्प्रियङ्गुतण्डुलैर्जुहोति अश्वस्यैवाङ्गानि सन्दधाति दशान्नानि जुहोति दशाक्षरा विराट् कृत्स्नस्यान्नाद्यस्यावरुध्यै प्रजापतिरश्वमेधमसृजत तगं सृष्टगं रक्षागस्य जिघागं सन् स एतान् प्रजापतिर्नक्तगं होमानपश्यत् तानजुहोत् तैर्वै स यज्ञात् रक्षागस्य पाहन् यन्नक्तगं होमान् जुहोति यज्ञादेवतैर्यजमानो रक्षागस्य पहन्ति आज्येन जुहोति सुवर्गस्य लोकस्य सन्तत्यै शताय स्वाहेत्याह शतायुर्वै पुरुषः शतवीर्यः आयुरेव वीर्यमवरुन्धे सहस्राय स्वाहेत्याह आयुर्वै सहस्रम् आयुरेवावरुन्धे अयुताय स्वाहा नियुताय स्वाहा अप्रयुताय स्वाहेत्याह त्रय इमे लोकाः इमानेव लोकानवरुन्धे अर्बुदाय स्वाहेत्याह वाग्वा अर्बुदं वाचमेवावरुन्धे न्यर्बुदाय स्वाहेत्याह यो वै वाचो भूमा तन्यर्बुदं वाच एव भूमा नमवरुन्धे समुद्राय स्वाहेत्याह समुद्रमेवाप्नोति मध्याय स्वाहेत्याह
मध्यमेवाप्नोति अन्ताय स्वाहेत्याह अन्तमेवाप्नोति परार्धाय स्वाहेत्याह परार्धमेवाप्नोति उषसे स्वाहा व्युष्ट्यै स्वाहेत्याह रात्रिर्वा उषाः अहर्व्युष्टिः अहोरात्रे एवावरुन्धे अथो अहोरात्रयोरेव प्रतितिष्ठति तायदुभयैर्दिवा वा नक्तं वा जुहुयात् अहोरात्रे मोहयेत् उषसे स्वाहा व्युष्ट्यै स्वाहोदेश्यते स्वाहोद्यते स्वाहेत्यनुदिते जुहोति उदिताय स्वाहा सुवर्गाय स्वाहा लोकाय स्वाहेत्युदिते जुहोति अहोरात्रयोरव्यतिमोहाय विभूर्मात्रा प्रभुस्पित्रेत्यश्वनामानि जुहोति उभयोरेवैनल्लोकयोर्नामधेयं गमयति आयनाय स्वाहा प्रायनाय स्वाहेत्युद्रावान् जुहोति सर्वमेवैनमस्कन्नगं सुवर्गं लोकं गमयति अग्नये स्वाहा सोमाय स्वाहेति पूर्वहोमान् जुहोति पूर्व एव द्विषन्तं भ्रातृव्यमतिक्रामति पृथिव्यै स्वाहान्तरिक्षाय स्वाहेत्याह यथा यजुरेवैतत् अग्नये स्वाहा सोमाय स्वाहेति पूर्वदीक्षा जुहोति पूर्व एव द्विषन्तं भ्रातृव्यमतिक्रामति पृथिव्यै स्वाहान्तरिक्षाय स्वाहेत्येकविगंशिनी दीक्षां जुहोति एकविगंशतिर्वै देवलोकाः द्वादशमासाः पञ्चर्तवः त्रय इमे लोकाः असावादित्य एकविगंशः एष सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै भुवो देवानां कर्मणेत्युर्तुदीक्षा जुहोति ऋतूनेवास्मै कल्पयति अग्नये स्वाहा वायवे स्वाहेति जुहोत्यनन्तरित्यै अर्वाङ्यज्ञः सङ्क्रामद्विद्याप्तिर्जुहोति सुवर्गस्य लोकस्याप्त्यै भूतं भव्यं भविष्यदिति पर्याप्तिर्जुहोति सुवर्गस्य लोकस्य पर्याप्त्यै आमे गृहा भवन्त्विद्याभूर्जुहोति सुवर्गस्य लोकस्याभूर्यै अग्निना तपोन्वभवदित्यनुभूर्जुहोति सुवर्गस्य लोकस्यानुभूत्यै स्वाहाधिमाधीताय स्वाहेति समस्तानि वैश्वदेवानि जुहोति समस्तमेव द्विषन्तं भ्रातृव्यमतिक्रामति दद्भ्यः स्वाहा हनूभ्यागस्वाहेत्यङ्गहोमान् जुहोति अंगे अंगे वै पुरुषस्य पाप्मोपश्लिष्टः अंगादंगादेवैनं पाप्मनस्तेन मुञ्चति अंज्येताय स्वाहा कृष्णाय स्वाहा अश्वेताय स्वाहेत्यश्वरूपाणि जुहोति रूपैरेवैनगं वर्धयति ओषधीभ्यः स्वाहा मूलेभ्यः स्वाहेत्योषधिहोमान् जुहोति द्वयो वा ओषधयः पुष्पेभ्योऽन्याः फलं गृह्णन्ति मूलेभ्योऽन्याः ता एवोभयैरवरुन्धे वनस्पतिभ्यः स्वाहेति वनस्पतिहोमान् जुहोति आरण्यस्यान्नाद्यस्यावरुद्ध्यै मेषस्त्वापचतैरवद्विद्यपाव्यानि जुहोति प्राणा वै देवा अपाव्याः प्राणानेवावरुन्धे कूप्याभ्यः स्वाहाभ्यः स्वाहेत्यपागं होमा अञ्जुहोति अप्सु वा आपः अन्नं वा आपः अद्भ्यो वा अन्नं जायते यदेवाद्भ्योऽन्नं जायते तदवरुन्धे अम्भागुंसि जुहोति अयं वै लोकोऽम्भागुंसि तस्य वसवोऽधिपतयः अग्निर्ज्योतिः यदम्भागुंसि जुहोति इममेव लोकमवरुन्धे वसूनागुंसायुज्यं गच्छति अग्निञ्ज्योतिरवरुन्धे नभागुंसि जुहोति अन्तरिक्षं वै नभागुंसि तस्य रुद्रा अधिपतयः वायुर्ज्योतिः यन्नभागुंसि जुहोति अन्तरिक्षमेवावरुन्धे रुद्रानागुंसायुज्यं गच्छति वायुञ्ज्योतिरवरुन्धे महागुंसि जुहोति असौ वै लोको महागुंसि तस्यादित्या अधिपतयः सूर्यो ज्योतिः यन्महागुंसि जुहोति अमुमेव लोकमवरुन्धे आदित्यानागुंसायुज्यं गच्छति
सूर्यं ज्योतिरवरुन्धे नमो राज्ञे नमो वरुणायेति यव्यानि जुहोति अन्नाद्यस्यावरुध्यै मयो भूर्वातो अभिवातोऽस्रा इति गव्यानि जुहोति पशूनामवरुध्यै प्राणाय स्वाहा व्यानाय स्वाहेति सन्तति होमान् जुहोति सुवर्गस्य लोकस्य सन्तत्यै तिताय स्वाहा तिताय स्वाहेति प्रमुक्तिर्जुहोति सुवर्गस्य लोकस्य प्रमुक्त्यै पृथिव्यै स्वाहान्तरिक्षाय स्वाहेत्याह यथा यजुरेवैतत् दत्वते स्वाहा दन्तकाय स्वाहेति शरीरहोमान् जुहोति पितृलोकमेव तैर्यजमानो वरुन्धे कस्त्वायुनक्ति सत्त्वायुनक्त्विति परिधीन् युनक्ति इमे वै लोकाः परिधयः इमानेवास्मै लोकान् युनक्ति सुवर्गस्य लोकस्य समष्ट्यै यः प्राणतो य आत्मदा इति महिमानौ जुहोति सुवर्गो वै लोको महः सुवर्गमेव ताभ्यां लोकं यजमानो वरुन्धे आब्रह्मन् ब्राह्मणो ब्रह्मवर्चसी जायतामिति समस्तानि ब्रह्मवर्चसानि जुहोति ब्रह्मवर्चसमेव तैर्यजमानो वरुन्धे जज्ञिबीजमिति जुहोत्यनन्तरित्यै अग्नये समनमत्पृथिव्यै समनमदिति सन्नति होमान् जुहोति सुवर्गस्य लोकस्य सन्नत्यै भूताय स्वाहा भविष्यते स्वाहेति भूता भव्यौ होमौ जुहोति अयं वै लोको भूतम् असौ भविष्यत् अनयोरेव लोकयोः प्रतितिष्ठति सर्वस्याप्त्यै सर्वस्यावरुध्यै यदक्रन्दः प्रथमं जायमान इत्यश्वस्तोमीयं जुहोति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेन आप्नोति सर्वं जयति यो अश्वमेधेन यजते चैनमेवं वेद यज्ञगं रक्षागस्य उचैनमेवं वेद ओम पाहन् यन्नक्तगं होमान् जुहोति यज्ञादेवतैर्यजमानो रक्षागस्य पहन्ति उषसे स्वाहा व्युष्ट्यै स्वाहेत्यन्ततो जुहोति सुवर्गस्य लोकस्य समष्ट्यै एकयूपो वैकादशिनी वा
अन्येषा यज्ञानायूपा भवन्ति एकविगंशिन्यश्वमेधस्य सुवर्गस्य लोकस्याभिजित्यै बैलुवो वा खादिरो वा पालाशो वा अन्येषा यज्ञक्रतूनायूपा भवन्ति राज्युदाल एकविंशत्यरत्निरश्वमेधस्य सुवर्गस्य लोकस्य समष्ट्यै नान्येषा पशूनान्ते जन्या अवद्यन्त्यश्वस्य पाप्मा वै ते जनी पाप्मनोपहत्यै प्लक्षशाखायामन्येषां पशूनामवद्यन्ति वेतसशाखायामश्वस्य अप्सुयो निर्वा अश्वः अप्सुजो वेतसः स एवास्य यो नाववद्यति यूपेषु ग्राम्यान् पशून्नियुञ्जन्ति आरोकेष्वारण्यान् धारयन्ति पशूनां व्यावृत्यै आग्राम्यान् पशून् लभन्ते प्रारण्यान् सृजन्ति पाप्मनोपहत्यै राज्युदालमग्निष्ठं मिनोति भ्रूणहत्याया अपहत्यै पौतुद्रवावभितो भवतः पुण्यस्य गन्धस्यावरुद्ध्यै भ्रूणहत्यामेवास्मादपहत्या पुण्येन गन्धेनो भयतः परिगृह्णाति षड्बैलुवा भवन्ति ब्रह्मवर्चसस्यावरुद्ध्यै षट्खादिराः तेजसोवरुद्ध्यै षट्पालाशाः सोमपीठस्यावरुद्ध्यै एकविंशतिः सम्पद्यन्ते एकविंशतिर्वै देवलोकाः द्वादश मासाः पञ्चर्तवः त्रय इमे लोकाः असावादित्य एकविंशः एष सुवर्गो लोकः सुवर्गस्य लोकस्य समष्ट्यै शतं पशवो भवन्ति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतितिष्ठति सर्वं वा अश्वमेध्याप्नोति अपरिमिता भवन्ति अपरिमितस्यावरुद्ध्यै ब्रह्मवादिनो वदन्ति कस्मात् सत्यात् दक्षिणतो अन्येषां पशूनामवद्यन्ति उत्तरतोऽश्वस्येति वारुणो वा अश्वः एषा वै वरुणस्य दिक् स्वायामेवास्य दिश्यवद्यति यदितरेषां पशूनामवद्यति शतदेवत्यन्तेनावरुन्धे चिते एग्नावधिवैतसे कटेष्वञ्चिनोति अप्सुयो निर्वा अश्वः अप्सुजो वेतसः स एवैनञ्यो नौ प्रतिष्ठापयति पुरस्तात् प्रत्यञ्चन्तु परञ्चिनोति पश्चात् प्राचीनङ्गो मृगं प्राणापानावेवास्मिन् सम्यञ्चौ दधाति अश्वन्तु परङ्गो मृगमिति सर्वहुत एताञ्जुहोति येषान् लोकानामभिजित्यै आत्मनाभिजुहोति सात्मानमेवैनगं सतनुं करोति सात्मामुष्मिन् लोके भवति य एवं वेद अथो वसोरेवधारान्तेनावरुन्धे इलुवर्दाय स्वाहा बलिवर्दाय स्वाहेत्याह संवत्सरो वा इलुवर्दः परिवत्सरो बलिवर्दः संवत्सरादेव परिवत्सरादायुरवरुन्धे आयुरेवास्मिन् दधाति तस्मादश्वमेधयाजी जरसा विस्रसामुल्लोकमेति एकविंशो अग्निर्भवति एकविंशस्तोमः एकविंशतिर्यूपा आह यथा वा अश्वावृषभा वा वृषाणः सग्स्फुरेरन् एवमेतत्स्तोमाः सग्स्फुरन्ते यदेकविंशाः ते यत्समृच्छेरन् हन्येता अस्य यज्ञः द्वादश एवाग्निस्यादित्याहुः द्वादशस्तोमः एकादशयूपा आह यद्वादशो अग्निर्भवति द्वादशमासा संवत्सरः संवत्सरेणैवास्मा अन्नमवरुन्धे यद्दशयूपा भवन्ति दशा अक्षरा विराट् अन्नं विराट् विराजैवान्नाद्यमवरुन्धे य एकादशः स्तन एवास्यैसः दुह एवैनान्तेन तदाहुः यद्वादशो अग्निस्याद्वादशस्तोम एकादशयूपा आह यथा स्थूरिनायायात् तादृक्तत् एकविंश एवाग्निस्यादित्याहुः एकविंशस्तोमः एकविंशतिर्यूपा आह यथा प्रष्टिभिर्याति तादृगेव तत् यो वा अश्वमेधे तिस्रः ककुभो वेद ककुद्धराज्ञा भवति एकविंशो अग्निर्भवति
एकविंशस्तोमः एकविंशतिर्यूपाः एतावा अश्वमेधे तिस्रः ककुभः य एवं वेद ककुद्धराज्ञा अम्भवति यो वा अश्वमेधे त्रीणि शीर्षाणि वेद शिरोहराज्ञा अम्भवति एकविंशो अग्निर्भवति एकविंशस्तोमः एकविंशतिर्यूपाः एतानि वा अश्वमेधे त्रीणि शीर्षाणि य एवं वेद शिरोहराज्ञा अम्भवति देवा वा अश्वमेधे पवमाने सुवर्गं लोकं न प्राजानन् तमश्वः प्राजानात् यदश्वमेधेष्वेन मेध्येनोदञ्चो बहिष्पवमानगं सर्पन्ति सुवर्गस्य लोकस्य प्रज्ञा अत्यै न वै मनुष्यः सुवर्गं लोकमञ्जसा वेद अश्वो वै सुवर्गं लोकमञ्जसा वेद यदुद्गातोद्गायेत् यथा क्षेत्रज्ञोऽन्येन पथा प्रतिपादयेत् तादृक्तत् उद्गातारमपरुध्या अश्वमुद्गीताय वृणीते यथा क्षेत्रज्ञोऽञ्जसा नयति एवमेवैनमश्वः सुवर्गं लोकमञ्जसा नयति पुच्छमन्वारभन्ते सुवर्गस्य लोकस्य समष्ट्यै हिङ्करोति सामैवाकः हिङ्करोति उद्गीत एवास्य सः पडबा उपरुन्धन्ति मिथुनत्वाय प्रजात्यै अथो यथोपगातार उपगायन्ति तादृगेव तत् उदगासीदश्वो मेध्य इत्याह प्राजापत्यो वा अश्वः प्रजापतिरुद्गीतः उद्गीतमेवावरुन्धे अथो ऋक्सामयोरेव प्रतितिष्ठति हिरण्येनोपाकरोति ज्योतिर्वै हिरण्यं ज्योतिरेव मुखतो दधाति यजमाने च प्रजासु च अथो हिरण्यज्योतिरेव यजमानः सुवर्गं लोकमेति पुरुषो वै यज्ञः यज्ञः प्रजापतिः यदश्वे पशून्नियुञ्जन्ति यज्ञादेव तद्यज्ञं प्रयुङ्क्ते अश्वन्तु परङ्गो मृगं तानग्निष्ठ आलभते सेनामुखमेव तत्सग्गिष्यति तस्माद्राजमुखं भीष्मं भावुकम् आग्नेयं कृष्णग्रीवं पुरस्ता अल्ललाटे पूर्वाग्निमेव तङ्कुरुते तस्मात्पूर्वाग्निं पुरस्तात् स्थापयन्ति पौष्णमन्वञ्चम् अन्नं वै पूषा तस्मात्पूर्वाग्नावाहार्यमाहरन्ति ऐन्द्रापौष्णमुपरिष्टात् ऐन्द्रो वै राजन्योन्नं पूषा अन्नाद्येनैवैनमुभयतः परिगृह्णाति तस्माद्राजन्यो अन्नादो भावुकः आग्नेयौ कृष्णग्रीवौ बाहुवोः बाहुवोरेव वीर्यं धत्ते तस्माद्राजन्यो बाहुबली भावुकः त्वाष्ट्रौ लोमशसक्थौ सख्योः सख्योरेव वीर्यं धत्ते तस्माद्राजन्य ऊरुबली भावुकः क्षितिपृष्ठौ बार्हस्पत्यौ पृष्ठे ब्रह्मवर्चसमेवोपरिष्टात् धत्ते अथो कवचे एवैते अभितः पर्यूहते तस्माद्राजन्यः सन्नद्धो वीर्यं करोति धात्रे पृषोदरमधस्तात् प्रतिष्ठामेवैतां कुरुते अथो इयं वै धाता अस्यामेव प्रतितिष्ठति शौर्यं बलक्षं पुच्छे उत्सेधमेव तं कुरुते तस्मादुत्सेधं भये प्रजा अभिसग्श्रयन्ति ॐ प्रजापतिरश्वमेधमसृजत सोऽस्मात् सृष्टोप अक्रामत् तमष्टादशिभिरनुप्रायुङ्क्त तमा अप्नोत् तमाप्त्वाष्टादशिभिरवारुन्ध यदष्टादशि न आलभ्यन्ते यज्ञमेव तैराप्त्वा यजमानोऽवरुन्धे संवत्सरस्य वा एषा प्रतिमा यदष्टादशिनः द्वादशमासाः पञ्चर्तवः संवत्सरो अष्टादशः यदष्टादशि न आलभ्यन्ते संवत्सरमेव तैराप्त्वा यजमानोऽवरुन्धे अग्निष्ठे अन्यान् पशूनुपाकरोति इतरेषु यूपेष्वष्टादशिनो जामित्वाय नवनवालभ्यन्ते सवीर्यत्वाय यदारण्यैः सग्स्थापयेत् यवस्येतां पिता पुत्रौ यद्भानः क्रामेयुः विदूरङ्ग्रामयोर्ग्रामान्तौ स्यातां ऋक्षीका पुरुषव्याघ्राः परिमोषिन आव्याधिनीस्तस्करा अरण्येष्वाजायेरन् तदाहुः अपशवो वा एते
यदारण्याः यदारण्यैः सग्स्थापयेत् क्षिप्रे यजमानमरण्यं मृतगं हरेयुः अरण्यायतनाह्यारण्याः पशव इति यत्पशून्नालभेत अनवरुद्धा अस्य पशवः स्युः यत्पर्यज्ञकृतानुत्सृजेत् यज्ञवेषसङ्कुर्यात् यत्पशूनालभते तेनैव पशूनवरुन्धे यत्पर्यज्ञकृतानुत्सृजत्ययज्ञवेषसाय अवरुद्धा अस्य पशवो भवन्ति न यज्ञवेषसम्भवति न यजमानमरण्यं मृतगं हरन्ति ग्राम्यैः सग्स्थापयति एते वै पशवः क्षेमो नाम सम्पिता पुत्राववस्यतः समध्वानः क्रामन्ति समन्तिकं ग्रामयोर्ग्रामान्तौ भवतः तर्क्षीकाः पुरुषव्याघ्राः परिमोषिन व्याधिनीस्तस्करा अरण्येष्वाजायेरन् प्रजापतिरकामयतोभौ लोकावरुन्धीयेति स एतानुभयान् पशू न पश्यत् ग्राम्यागिश्चारण्यागिश्च तानालभत तैर्वै स उभौ लोकाववारुन्ध ग्राम्यैरेव पशुभिरिमं लोकमवारुन्ध आरण्यैरमुं यद्ग्राम्यान् पशूनालभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः अनवरुद्धो वा एतस्य संवत्सर इत्याहुः य इत इतश्चातुर्मास्यानि संवत्सरं प्रयुङ्क्त इति एतावान् वै संवत्सरः यच्चातुर्मास्यानि यदेते चातुर्मास्याः पशव आलभ्यन्ते प्रत्यक्षमेव तैः संवत्सरं यजमानो वरुन्धे विवा एष प्रजया पशुभिरुध्यते यत्संवत्सरं प्रयुङ्क्ते संवत्सरः सुवर्गो लोकः सुवर्गं तु लोकन्नापराध्नोति प्रजा वै पशव एकादशिनी यदेत ऐकादशिनाः पशव आलभ्यन्ते साक्षादेव प्रजां पशून् यजमानो वरुन्धे प्रजापतिर्विराजमसृजत सा सृष्टाश्वमेधं प्राविशत् तान् दशिभिरनुप्रायुङ्क्त तामा अप्नोत् तामाप्त्वादशिभिरवारुन्ध यद्दशिन आलभ्यन्ते श्रेयोपसीय आयत्सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागिस्तेजस्वानातपग्यस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः ॐ विराजमेव तैराप्त्वा यजमानो वरुन्धे एकादश दशत आलभ्यन्ते एकादशाक्षरात्रिष्टुप् त्रैष्टुभाः पशवः पशूनेवावरुन्धे वैश्वदेवो वा अश्वः नानादेवत्याः पशवो भवन्ति अश्वस्य सर्वत्वाय नानारूपा भवन्ति तस्मात् नानारूपाः पशवः बहुरूपा भवन्ति तस्मात् बहुरूपाः पशवः समृद्ध्यै
यद्ग्राम्यान् पशूना लभते इममेव तैर्लोकमवरुन्धे यदारण्यान् अमुन्तैः उभयान् पशूना लभते ग्राम्यागिश्चारण्यागिश्च उभयोर्लोकयोरवरुध्यै उभयान् पशूना लभते ग्राम्यागिश्चारण्यागिश्च उभयस्यान्नाद्यस्यावरुध्यै उभयान् पशूना लभते ग्राम्यागिश्चारण्यागिश्च उभयेषां पशूनामवरुध्यै त्रयस्त्रयो भवन्ति त्रय इमे लोकाः येषान् लोकानामाप्त्यै येषान् लोकानां क्लृप्त्यै पर्यग्निकृतानारण्यानुत्सृजन्त्यहिगंसायै युञ्जन्ति ब्रद्धमित्याह असौ वा आदित्यो ब्रद्धः आदित्यमेवास्मै युनक्ति अरुषमित्याह अग्निर्वा अरुषः अग्निमेवास्मै युनक्ति चरन्तमित्याह वायुर्वै चरन् वायुमेवास्मै युनक्ति परितस्थुष इत्याह इमे वै लोकाः परितस्थुषः ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति युञ्जन्ति ब्रद्धमित्याह असौ वा आदित्यो ब्रद्धः आदित्यमेव पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति स्वाहा नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा